अथ श्रीनारायणकवच राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे स्त्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा हि नः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच तोतां नृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे यद्यथोरसे मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापं पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदाष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् दयशीर्षा मां पथिः देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादमताञ्चनां ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कले कालमलात् प्रपातु धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर
मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उदार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमात् समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषेण्यमाशु कक्ष्यं यथा वातसखो हुताशः गदे शनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजिता प्रियासि कूष्माण्डवेनायकयक्षरक्षो भूताग्रहाश्चूर्णचूर्णयारीन् त्वं यातु दाना प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिगमधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षततन्द्रछादये द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नां रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयं प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वात्पद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षुदिक्षोर्ध्वमदः समन्ता दन्तरबहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावा संस्पृशेत् सद्यः साध्वसात् समुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहो सौमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिर्भिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां
स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छतः क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान्। श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा हि नः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच तोतां कृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे यद्यथोरसे मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणं तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायाम्रसिंहोऽसुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदाष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् दयशीर्षा मां पथिः देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा
यज्ञश्च लोकादमताञ्चनां ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कलकिः कले कालमलात् प्रपातो धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उदार्धरात्रे निशीथ एकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमात् समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषेण्यमाशु कक्ष्यं यथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजिता प्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहाश्चूर्णचूर्णयारीन् त्वं यातु दाना प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिगमधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षततन्द्रछादये द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नां रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयं प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वात्पद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता दन्तरबहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् समुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो
व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिर्भिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सविमानो यवाक्षिराः सवालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामस्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा हिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच तौतां कृपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नयेद्भय आगते पादयोर्जानुनोरूर्वो रुदरे यद्यथोरसे मुखे शिरस्यानुपूर्व्यां दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चापां पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायाम्रसिंहोऽसुरयोऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदाष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे
स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् दयशीर्षा मां पथिः देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादमताञ्चनां ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कलकिः कले कालमलात् प्रपातु धर्मावनायो रुकृतावतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमात्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिषेण्यमाशु कक्ष्यं यथा वात सखो हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजित प्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णचूर्णयारीन् त्वं यातु दाना प्रमथ प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिगमधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं क्षततन्द्रछादये द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नां रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयं प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वात्पद्भ्यो हरेर्नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपेर्णः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्ता
दन्तरबहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्निदमाख्यातं वरमनारायणात्मकं विजेस्यस्यञ्जसा येन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोस मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रिर्भिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो यवाक्षिराः सवालखिल्यवचना दस्थिन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतः क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवर्मकथनं नामाष्टमोऽध्यायः। श्रीनारायणार्पणमस्तु।